अथ श्रीचतुश्श्लोकिः स्वादयन्निह सर्वेषाम् त्रय्यन्तार्थम् सुदुर्ग्रहम् स्तोत्रयामास योगीन्द्रस्तं वन्दे यामुनाह्वयम् यत्पादाम्भोरुहध्यान विध्वस्ताशेष कल्मषः वस्तुतामुपयातोऽहम् यामुनेयम् नमामि तम् कान्तस्ते पुरुषोत्तमः फणिपतिः शय्यासनम् वाहनम् वेदात्मा विहगेश्वरो यवनिका माया जगन्मोहिनी ब्रह्मेशादिसुरव्रजः सदयितःस दासी गणः श्रीरित्येव च नाम ते भगवति ब्रूमः कथम् त्वाम् वयम् यस्यास्ते महिमानमात्मन इव त्वद्वल्लभोऽपि प्रभुः नालं मातुमि यत्तया निरवधिम् नित्यानुकूलम् स्वतः ताम् त्वाम् दास इति प्रपन्न इति च स्तोष्याम्यहम् निर्भयः लोकैकेश्वरि लोकनाथ दयिते दान्ते दयाम् ते विदन् ईष त्वत्करुणा निरीक्षणसुधा सन्धुक्षणाद्रक्ष्यते नष्टम् प्राक्तदलाभतस्त्रिभुवनम् सम्प्रत्यनन्तोदयम् श्रेयो न ह्यरविन्द लोचन कान्ता प्रसादादृते संसृत्यक्षर वैष्णवाध्व सुदृणाम् सम्भाव्यते कर्हिचित् शान्तानन्त महाविभूति परमम् यद्ब्रह्म रूपम् हरेर्मूर्तम् ब्रह्म हरेर ततोऽपि तत्प्रियतरम् रूपम् यदत्यद्भुतम् यान्यन्यान्यथा सुखं विहरतो रूपाणि सर्वाणि तान्याहुः स्वैरनुरूपविभवैर्गाढोपगूढानि ते आकारत्रयसम्पन्नामरविन्दनिवासिनीम् अशेष जगदीषित्रीम् वन्दे वरदवल्लभाम्